ते अजितयज्ञभावना त्रयीं तनुं स्वां परिथुन्वते नमः यद्रोमगर्त्येषु निलिल्युरत्वराः तस्मै नमः कारणसूकरायते रूपं तवै तन्ननु दुष्कृतात्मनां दुद्दर्शनं देव यतत्वरात्मकम् छन्दांसि यस्य त्वचि बर्हिरोम स्वाच्यं दृशि त्वङ्घृषचातुर्होत्रम् सृप्तुण्ड आसीत्स्रुवईश नासयोरिडोदरे चमसा कर्णरन्ध्रे प्राशित्रमासे कसनेग्रहास्तु ते यच्चणन्ते भगवन्नग्रिहोत्रम् दीक्षानुजन्मोपसदः शिरोधरं त्वम्प्रायणीयो दयनीयदंष्टः जिह्वाप्रवर्गस्तव शीर्षकं क्रतो चितयो चितयोऽसवोहिते सोमस्तुरेतः सवनान्यवस्थितिः संस्थाविभेदास्तव देवदातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वम् सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजायानुभाविता ज्ञानाय विद्या गुरवे नमो नमः तंष्ट्राग्रकोट्या स्वयात्रुता विराजते भूधरः भूसः भूदर यथा वन्नान्निःसरतो दताधृता पतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनादतदाधृतेन ते चकास्ति घनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमा संस्थापयेनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरम् पिता विधेम चास्यै नमसा सह त्वया स्वतेजो स्वतेजोवाग्निवारणावधा कः श्रद्धीतान्यत्तमस्तव प्रभो रसां गताय भुव उद्विबर्हणं न असो त्वयि विश्वविस्मये व्योमाय एतं सत्सृजेति विस्मयम् विधुन्वता वेदमयं निजं वपुर्चनस्तप सत्यनिवासिनो वयं सटाशिकोद्धूतशिवाम्बुबिन्दुभिर्वमृज्यमाना भृशमीश पाविता स वैबत भ्रष्टमतिस्तवैषते यः कर्मणां पारमपारकर्मणा यद्योगमायागुणयोगमोहितं विश्वं समस्तं भगवन्विदेहिशम् इति श्रीमद्भागवते महापुराणे तृतीयस्कन्धे श्रीवराहप्रादुर्भावो नाम त्रयोदशोऽध्यायः ॐ नमो नारायणाय ॐ श्रीवराहाय नमः